एकनवतितमः सर्गः। रावणिवधः। सहताश्व महातेजा भूमौ तिष्ठन् निशाचरः इन्द्रजित्परमक्रुद्धः सम्प्रज्ज्वालतेजसा तौ धन्विनौ जघिंसन्तावन्योन्यमीषुभिर्भृशं विजयेनाभिनिष्क्रान्तौ वने गजवृषाविव निर्वहयन्त्यश्चान्योन्यन्ते राक्षसवनौकसः भर्तारन्न जहुर्युद्धे सम्पतन्तः सतस्ततः ततस्तान् राक्षसान् सर्वान् हर्षयन् रावणात्मजः स्तुवानो हर्षमाणाश्च इदं वचनमब्रवीत् तमसा बहुले नेमाः संसक्ता सर्वतो दिशः नेह विज्ञायते स्वो वा परो वा राक्षसोत्तमाः धट्टं भवन्तो युध्यन्तु हरिणां मोहनाय वै अहन्तो रथमास्थाय आगमिष्यामि संयुगं तथा भवन्तः कुर्वन्तु यथेमे काननौकसः न युध्ययुर्दुरात्मानः प्रविष्टे नगरं मयि इत्युक्त्वा रावणसुतो वञ्चयित्वा वनौकसः प्रविवेशपुरीं लङ्कां रथहेतोरमित्रः स रथं भूषयित्वा तु रुचिरं हेमभूषितं प्रासासीशतसम्पूर्णं युक्तं परमवाजिभिः अधिष्ठितं हयज्ञेन सूतो नाप्तोपदेशिना आरुरोह महातेजा रावणिः समितिञ्जयः स राक्षसगणैर्मुख्यैर्वृतो मन्दोदरीसुतः निर्ययौ नगरात् तूर्णं कृतान्तफलचोदितः सोऽभिनिष्क्रम्य नगरात् इन्द्रजित्परवीरः आभ्ययाज्जवनैरश्वैः लक्ष्मणं स विभीषणं ततो रथस्थमालोक्य सौमित्री रावणात्मजं वानराश्च महावीर्या राक्षसाश्च विभीषणः विस्मयं परमं जग्मुः लाघवात् तस्य धीमतः रावणश्चापि संक्रुद्धोरणे वानरयूथपान् पातयामास बाणौखैः शतशोऽथ सहस्रशः स मण्डलीकृतधनु रावणिः समतिञ्जयः हरीनभ्यहनत्क्रुद्धः परं लाघवमास्थितः ते वध्यमाना हरयो नाराचैर्भीमविक्रमाः सौमित्रीं शरणं प्राप्ताः प्रजापतिमिव प्रजाः ततः समरकोपेन ज्वलितो रघुनन्दनः चिच्छेदाकार्मुकं तस्य दर्शयन् पाणिलाघवं सोऽन्यत् कार्मुकमादाय सज्जं चक्रत्वरन्निव तदप्यस्य त्रिभिर्बाणैर्लक्ष्मणो निरकृन्तत अथैनं छिन्नधन्वानमाशे विषविषोपमैः विव्याधोरसि सौमित्री रावणं पञ्चभिः शरैः ते तस्य कार्यं निर्भिद्य महाकार्मुकनिःसृतात् निपेतुर्धरणीं बाणा रक्ता इव महोरगाः स भिन्नवर्मा रुधिरं वामन्वक्त्रेण रावणिः चक्राः कार्मुकश्रेष्ठं दृढज्यं बलवत्तरं स लक्ष्मणं समुद्दिश्य परं लाघवमास्थितः अवर्ष शरवर्षाणि वर्षाणि वा पुरन्दरः मुक्तमिन्द्रजिता तत्तु शरवर्षमरिन्दमः अवारयत सम्भ्रान्तो लक्ष्मणः सुदुरासदं दर्शयामास च तदा रावणिं रघुनन्दनः असम्भ्रान्तो महातेजास्तदद्भुतमिवाभवत् ततस्तान् राक्षसान् सर्वान् स्त्रीभिरेकैर्कमाहवे अविद्यत परमक्रुद्धः शीघ्रास्तं सम्प्रदर्शयन् राक्षसेन्द्रसुतं चापि बाणौखैः समताडयत् सोऽतिविद्धो बलवता शत्रुना शत्रुघातिना असक्तं प्रेषयामास लक्ष्मणाय बहून् शरान् तान् प्राप्तान् श्रितैर्बाणैर्चिच्छेद रघुनन्दनः सारथेरस्य चरणैरथिनो रघुसत्तमः शिरो जहार धर्मात्मा भल्लेन नतपर्वणा आसूतास्ते हयास्तत्र रथमुहुरविक्रमाः मण्डलान्यभिधावन्तस्तदद्भुतमिवाभवत् अमर्षवशमापन्नः सौमित्रिदृढविक्रमः प्रत्यविध्यथयां तस्य शरैर्वित्रासयन् रणे अमृष्यमाणस्तत्कर्म रावणस्य सुतो बले विव्याथ दशभिर्बाणैः सौमित्रीं ताममर्षणं ते तस्य वज्रप्रतिमाः शराः सर्पविषोपमाः विलयं जग्मुराहत्य कवचं काञ्चनप्रभम् आभेद्य कवचं मत्वा लक्ष्मणं रावणात्मजः ललाटे लक्ष्मणं बाणैः सुपुङ्खैः स्त्रीभिरिन्द्रजित् अविद्यत परमक्रुद्धः शीघ्रास्तञ्च प्रदर्शयन् ते पृषत्कलैर्ललाटस्थैः शुशुभे रघुनन्दनः रणाग्रे समरश्लाघी त्रिशङ्ग इव पर्वतः स तथा ह्यर्दितो बाणैः राक्षसेन महामृथे तमाशु प्रतिविव्याथ लक्ष्मणः पञ्चभिश्शरैः विकृष्येन्द्रजितो युद्धे वदने शुभकुण्डले लक्ष्मणेन्द्रजितो वीरो महाबलशरासनौ अन्योन्यं झग्नतुर्बाणैर्विशिखैर्भीमविक्रमौ ततः शोणितदिग्धाङ्गौ लक्ष्मणेन्द्र जितावभौ रणेतो रेजितुर्वीरो पृषिताविव किंचुकौ तौ परस्परमभ्येत्य सर्वगात्रेषु धन्विनौ घोरैर्विव्यधतुर्बाणैः कृतभावावभौ जये ततः समरकोपेन संयुक्तो रावणात्मजः विभीषणं त्रिभिर्बाणैर्विव्याथ वदने शुभे आयो मुखैस्त्रिभिर्विद्ध्वा राक्षसेन्द्रं विभीषणं मेकेनाभिविव्याथ तान् सर्वान् हरियूथपान् तस्मै दृढतरं क्रुद्धो जगान गदया हयान् विभीषणो महातेजा रावणेः स दुरात्मनः स हताश्वादवप्लुत्य रथान् निहतसारथेः रथशक्तिं महातेजाः पितृव्याय ममोचः
तामापतन्तीं सम्प्रेक्ष्य सुमित्रानन्दवर्धनः चिच्छेद निशितैर्बाणैर्दशधा सापतद्भवेत् तस्मै दृढधनुक्रुद्धो हताश्वाय विभीषणः वज्रस्पर्शसमान् पञ्च ससर्जोरसी मार्गणान् ते तस्य कायं निर्भित्य रुक्मपुङ्खा निमित्तकाः भवर्लोहिता दिग्धा रक्ता इव महोरगाः स पितृव्याय संक्रुद्ध इन्द्रजिच्छरमाददे उत्तमं रक्षसां मध्ये यमदत्तं महाबलः तं समीक्ष्य महातेजा महेशं तेन संहितं लक्ष्मणोऽप्यातदे बाणमन्यं भीमपराक्रमः कुबेरेण स्वयं स्वप्ने स्वस्मै दत्तं महात्मना दुर्जयं दुर्विषह्यन्मासा सेन्द्रैरपि सुरासुरैः तयोस्ते धनुषि श्रेष्ठे बाहुभिः परिकोपमैः विकर्षमाणे बलवत् क्रौञ्चाव्यवचुकुजतुः ताभ्यां तौ धनुषि श्रेष्ठे संहितौ सायकोत्तमौ विकर्षमाणो वीराभ्यां भृशं जज्ज्वलतु श्रिया तौ भासयन्तावाकाशं धनुर्भ्यां विशिकौचितौ मुखेन मुखमाहत्य साम्निपेत तु रोजसा सन्निपातस्तयोरासीच्चरयोर्घोररूपयोः साधूम विस्फुलिङ्गश्च तेजोऽग्निर्दारुणो भवत् तौ महाग्रहसङ्काशामन्योन्यं सन्निपत्य च सङ्ग्रामे शतधायान्तो मेदिन्यां विनिपेततुः शरो प्रतिहतौ दृष्ट्वा तावभौ रणमूर्धने व्रीडितौ जातरौष च लक्ष्मणेन्द्रजितौ तदा सुसंरब्धस्तु सौमित्रिरस्तं वारुणमाददे रौद्रं महेन्द्रजिद्युद्धे व्यसृजद्युधि निष्ठितः तेन तद्विहितं त्वस्त्रं वारुणं परमाद्भुतं ततः क्रुद्धो महातेजा इन्द्रजित् समितिञ्जयः आग्नेयं सन्दधे दीप्तं सलोकं संक्षिपन्निव सौरेणास्त्रेण तद्वीरो लक्ष्मणः प्रत्यवारयत् अस्त्रं निवारितं दृष्ट्वा रावणः क्रोधमूर्छितः असुरं शत्रुनाशाय घोरमस्त्रं समाददे तस्माच्चापाद्विनिष्पेतुः भास्वराकूटमुत्कराः शूलानि च भुसुण्ड्यश्च गदाः खड्गाः परश्वताः तद्दृष्ट्वा लक्ष्मणः संख्ये घोरमस्त्रमथासुरम् अवार्यं सर्वभूतानां सर्वशत्रुविनाशनं महेश्वरेण द्युतिमांस्तद्वस्त्रं प्रत्यवारयत् तयोः सुतुमुलं युद्धं सम्बभूवाद्भूतोपमं गगनस्थानि भूतानि लक्ष्मणं पर्यवारयन् भैरवाभिरुते भीमे युद्धे वानररक्षसां भूतैर्बहुभिराकाशं विस्मितैरावृतं बभौ ऋषयः पितरो देवा गन्धर्वा गरुडोरगाः शतकृतं पुरस्कृत्य रक्षुर्लक्ष्मणं रणे अथान्यं मार्गणश्रेष्ठं सन्धते राघवानुजः हुताशनसमस्पर्शं रावणात्मजदारणं सपुत्रमनुवृत्ताङ्गं सुपर्वाणं सुसंस्थितं सुवर्णविकृतं वीरः शरीरान्तकरं शरं दुरावारं दुर्विषह्यं राक्षसानां भयावहम् विषप्रख्यं देवसङ्गैः समर्चितं येन शक्रो महातेजा दानवान् जयत्प्रभुः पुरादैवासुरे युद्धे वीरवान् हरिवाहनः तदैन्द्रमस्त्रं सौमित्रिः संयुगेष्वपराजितं शरश्रेष्ठं धनुश्रेष्ठे नरश्रेष्ठोऽभिसन्दधे सन्धायामित्रतरणं विचकर्ष जरासनं सज्यमायम्य दुर्धर्षं कालो लोकक्षय यथा सन्धाय धनुषि श्रेष्ठ विकर्षन्निदमब्रवीत् लक्ष्मीवान् लक्ष्मणो वाक्यमर्थ साधकमात्मनः धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे चाप्रतिद्वन्द्वं शरैणं जहि रावणिम् इत्युक्त्वा बाणमार्कणं विकृष्य तमजिंहगं लक्ष्मणः समरे वीरः ससर्जेन्द्रजितं प्रति ऐन्द्रास्त्रेण समायोज्य लक्ष्मणः परवीरः सशिरः सशिरस्त्राणं श्रीमज्ज्वलितकुण्डलं प्रमथ्येन्द्रजितः कायात् पातयामास भूतले तद्राक्षसतनूजस्य छिन्नस्कन्धं शिरोमहत् तपनीयनिभं भूमौ ददृशे रुधिरोक्षितम् अतस्तु निपपाताशु धरण्यां रावणात्मजः कवची सशिरस्त्राणो विध्वस्तः सशरासनः चक्रुदस्ते ततः सर्वे वानराः स विभीषणाः हृष्यन्तो निशते तस्मिन् देवावृत्रवधे यथा अथान्तरिक्षे देवानां ऋषीणां च महात्मनाम् अभिजज्ञे च सन्नादो गन्धर्वाप्सरसामपि पतितं तमभिज्ञाय राक्षसी सा महाचमोः वध्यमाना दिशो भेजे हरिभिर्जितकाशभिः वानरैर्वध्यमानास्ते शास्त्राण्युत्सृज्य राक्षसाः लङ्काम् अभिमुखा शुश्रुर्नष्टसंज्ञाः प्रधाविताः दुद्रुवुर्बहुधा भीता राक्षसाः शतशोदिशः त्यक्त्वा प्रहरणान् सर्वे पट्टसासी परश्वधान् केचिल्लङ्कां परित्रस्ताः प्रविष्टा वानरार्दिताः समुद्रे पतिताः केचित् पर्वतमाश्रिताः हतमिन्द्रजितं दृष्ट्वा शयानं समरक्षतौ राक्षसानां सहस्रेषु न कश्चित् प्रत्यदृश्यत यथास्तन् गत आदित्ये नावतिष्ठन्ति रश्मयः तथा तस्मिन् निवतिते राक्षसास्ते गतादिशः शान्तरश्मिरिवादित्यो निर्वाणेव पावकः स बभूव महातेजा
व्यपातस्तगतजीवितः प्रशान्तपीडा बहुलो नष्टारिष्टः प्रतापवान् बभूव लोकः पतिते राक्षसेन्द्रसुते तदा हर्षञ्च शक्रो भगवान् सह सर्वैः सुरष्टभैः जगाम निहते तस्मिन् राक्षसे पापकर्मणि आकाशे चापि देवानां शुश्रुवे दुन्दभिस्वनः नृत्यद्भिरप्सरोभिश्च गन्धर्वैश्च महात्मभिः ववृषुः पुष्पवर्षाणि तदद्भुतमभूत् तथा प्राशंसुर्हते तस्मिन् राक्षसे क्रूरकर्मणि शुद्धा आपोदिशश्चैव जहुर्दैत्यदानवाः अजग्मुः पतिते तस्मिन् सर्वलोकभयावहे ऊचुश्च सहिताः सर्वे देवगन्धर्वदानवाः विज्वराः शान्तकलुषा ब्राह्मणा विचरन्त्विति ततोऽभ्यनन्तन् सम्मृष्टाः समरे हरियूथपाः तमप्रतिबलं दृष्ट्वा हतं नैरृतपुङ्गवं विभीषणो हनूमांश्च जाम्बवांश्चक्षुर्यूथपः विजयेनाभिनन्दन्तस्तुष्टुभुश्चापि लक्ष्मणं क्वेलन्तश्च नदन्तश्च गर्जन्तश्च प्लवङ्गमाः लब्धलक्षा रघुसुतं परिवार्योपतस्तिरे लाङ्गूलानि प्रविध्यन्तः स्फोटयन्तश्च वानराः लक्ष्मणो जयतीत्येवं वाक्यं विश्रावयंस्तदा अन्योन्यञ्च समाश्लिष्य कपयो हृट्टमानसा चक्रुरुच्छावचनुगा राघवाश्रयजाहताः तदसुरकमथाभीक्ष्य हृष्टाः प्रियसहृदो युधि लक्ष्मणस्य कर्म परममुपलभं मनःप्रहर्षं विनिहतमिन्द्ररिपुं निशम्यदेवाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे रावणिवधो नाम 91तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।